शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संस्परात् पुरुषां सर्वतो जयमंगलम् लाभस्तेषां जयस्तेषां कुतस्तेषां पराभव येषामिन्दीवरश्याम हृदयस्थो जनार्दनः आपदामापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ఓం అపవిత్ర పవిత్రో వా అపవిత్ర పవిత్రో వా సర్వావస్థాంగతోపి వా యస్మరేత పుండరీకాక్షం సబాహ్యాభ్యంతర శుచిః పుండరీకాక్ష పుండరీకాక్ష పుండరీకాక్షాయ నమః। शुद्धोदकं समर्पयामि गन्धद्वारान्दुराधर्षां नित्यपुष्टाङ्करेषणीं ईश्वरीकुं सर्वभूतानां तामिवोपह्वये श्रियं गन्धान् धारयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमानि धारयामि सकलोपचारार्थे पुष्पाणि पूजयामि। पुव्वुलु पेट्टु गड्डपैन आयनेते परायणे दर्वा आरोहन्त पुष्पणेः हृदाश्च पुण्डरीकाणि समुद्रस्य गृहा इमे इति पुष्पाणि पूजयामि। सुमुखश्चेकदन्तश्च कपिलोर्गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप धूम्रकेतुर्गणाध्यक्षो फालचन्द्रो गजानन वक्रतुण्डः शूर्पकर्णा हेरम्बः स्कन्दपूर्वज षोडशैतानि नामानि य पठेच्छ्रुयादपि विद्या